ॐ शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परम् ब्रह्म तस्मै श्रीगुरवे नमः। उज्जद्भानुसहस्रकोटिसदृशाम् केयूरहारोज्ज्वलाम् बिम्बोष्ठीम् स्मितदन्तपङ्क्तिरुचिराम् पीताम्बरालङ्कृताम् विष्णुब्रह्मसुरेन्द्रसेवितपदाम् तत्त्वस्वरूपाम् शिवाम् मीनाक्षीम् प्रणतोऽस्मि सन्ततमहम् कारुण्यवाराम् निधिम्। मुक्ताहारलसत्किरीटरुचिराम् पूर्णेन्दुवक्त्रप्रभाम् सिञ्जन्नूपुरकिङ्किणीमणिधराम् पद्मप्रभाभासुराम् भक्ताभीष्टफलप्रदाम् गिरिसुताम् वाणीरमासेविताम् मीनाक्षीम् प्रणतोऽस्मि सन्ततमहम् कारुण्यवाराम् निधिम्। श्रीविद्याम् शिववामभागनिलयाम् ह्रीङ्कारमन्त्रोज्ज्वलाम् श्रीचक्राङ्कितबिन्दुमध्यवसतिम् श्रीमत्सभानायकीम् श्रीमत्षण्मुखविघ्नराजजननीम् श्रीमज्जगन्मोहिनीम् मीनाक्षीम् प्रणतोऽस्मि सन्ततमहम् कारुण्यवाराम् निधिम्। श्रीमत्सुन्दरनायकीम् भयहराम् ज्ञानप्रदाम् निर्मलाम् श्यामाभाम् कमलासनार्चितपदाम् नारायणस्यानुजाम् वीणा वेणुमृदङ्गवाद्यरसिकाम् नानाविधाम् अम्बिकाम् मीनाक्षीम् प्रणतोऽस्मि सन्ततमहम् कारुण्यवाराम् निधिम्। नानायोगिमुनीन्द्रहृत्सुवसतीम् नानार्थसिद्धिप्रदाम् नानापुष्पविराजिताङ्घ्रियुगलाम् नारायणेनार्चिताम् नादब्रह्ममयीम् परात्परतराम् नानार्थतत्त्वात्मिकाम् मीनाक्षीम् प्रणतोऽस्मि सन्ततमहम् कारुण्यवाराम् निधिम्।